अस्मिन् प्रपंचे मानवः प्रतिदिनं अनेकान् जन्तून् संहरति। तेषु केचन आहारार्थम्, अन्ये केचन आरोग्यार्थम्, अपरे केचन विनोदार्थम्, पुनः केचन विनाकारणं हन्यन्ते। जीवने हिंसा यद्यपि अनिवार्या भवति, तथापि तस्याः अवधिः वर्तते, विधानमपि वर्तते। किञ्च अस्मिन् प्रपञ्चे एकं प्राणिनम् आधारीकृत्य अन्ये प्राणिनः जीवन्ति। उदाहरणार्थं पश्यामः, एकं पक्षिणम् आधारीकृत्य बहवः पक्षिसेवकाः जीवन्ति। यदि वयं निर्दाक्षिण्यं तं पक्षिणं हन्मः चेत् पक्षिसेवकाः सर्वे अनाथाः भविष्यन्ति। अतः यावच्छक्ति मानवैः प्राणिहिंसा त्याज्या एव भवति। यदि कस्यापि जन्तोः हिंसा अनिवार्या भवति, तदा यथा बाधा न भवति तथा स जन्तुः हन्तव्यः। ईश्वर सर्वभूतानां हृद्देशे अर्जुन तिष्ठति इति भगवदुक्त्या सर्वेष्वपि प्राणिषु आत्मरूपत्वेन भगवान् तिष्ठत्येव। अत्र हन्यमानस्य एकस्य मूकप्राणिनः मानसिकी वेदना कथं भवति इति प्रदर्श्यते। कृपया शृण्वन्तु, श्रुत्वा प्राणिनाम् उपरि दयां प्रदर्शयन्तु। एकम् अरण्यम् अस्ति, तस्मिन् अरण्ये कश्चन व्याधः सञ्चरति। एका मृगी तस्य दृष्टिपथम् आगता। सः तां मृगीं लक्ष्यीकृत्य एकं निशितं बाणम् अमुञ्चत्। स च बाणः तस्याः मृग्याः गले व्यायतपातम् अक्षिणोत्। असह्यवेदनया सा मृगी नितरां खिन्ना अभवत्। तस्याः मरणम् आसन्नम् अभवत्। एतस्मिन्नन्तरे तस्याः सेवकाः स्मृतिपथम् आगताः। तस्याः मातृत्वमपि प्रबुद्धम् अभवत्। सा व्याधम् अतिदीनम् एवं प्रार्थयति, हे व्याध, भवान् मम सर्वान् अङ्गान् छित्त्वा नयतु, परन्तु स्तनम् एकं चेयतु। कुत इति चेत् मम शिशवः हरिततृणकवलमपि स्वयं खादितुं न समर्थः, अतः ते मम आगमनाय प्रतीक्षां कुर्वन्तः, दिशं वीक्षमाणाः तिष्ठन्ति। ते मया पाययितव्याः, तानहं क्षीरं पाययामि। यद्यहं तान् क्षीरं न पाययामि, ते अवश्यं मरिष्यन्ति। अतः कृपया स्तनम् एकम् उक्त्वा अन्यत् सर्वं स्वीकुरु। कारुण्यपूरितं तस्याः आक्रन्दनं भवन्तः स्वयं पश्यन्तु। यावच्छक्ति प्राणिहिंसां त्यजन्तु। आदाय मांसमखिलं स्तनवर्ज्यमङ्गान् मां मुञ्च वागुरिक यामि कुरु प्रसादम्। सीदन्ति शष्पकबलग्रहणानभिज्ञाः मन्मार्गवीक्षणरताः शिशवो मदीयाः। प्राणिनः रक्षन्तु, पर्यावरणं परिरक्षन्तु।